श्रियःकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते। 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 श्रियःकान्ताय कल्याणनिधये
निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते
श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम्
श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय मङ्गलं मङ्गलायते।